मित्राणि शुभसन्ध्या। काण्ट्राक्ट् हैस्कूल् टीचर् विंशति द्वाविंशति अथवा त्रयोविंशति निमित्तं ये खलु सिद्धतां कुर्वन्ति तेषां कृते अद्य अत्र पुनः वयं संस्कृतभाषाशिक्षणपद्धति अथवा संस्कृतभाषामनोविज्ञानं सम्पर्कीय केचन प्रश्नान् अत्र आलोचनां कुर्मः। अत्र वयं सप्तमदिवसे वयं सर्वे अत्र स्मः। पूर्वं षड्सु दिवसेषु भिन्नभिन्नरूपेण संस्कृतभाषायाः शिक्षणस्य उद्देश्यं महत्त्वं पुनश्च शिक्षणपद्धतिसम्पर्के केचन प्रश्नानां विषये आलोचनं कृतवन्तः एव। सम्प्रति पुनश्च एव तादृश केचन परीक्षोपयोगी महत्त्वपूर्णप्रश्नान् एव अत्र भवतां पुरस्तादेव स्थापयामि। भवन्तः एतेषाम् उत्तरं सम्यक् उत्तराणि ये जानन्ति ते वक्तुम् अर्हन्ति, अन्यथा ये न जानन्ति ते सम्पूर्णं सत्रं पश्यन्तु, प्रत्येकप्रश्नम् अपि किं सम्यक् उत्तरं भवति तदपि अवगच्छन्तु एव। एतावत्पर्यन्तं यदि भवन्तः न प्रविष्टवन्तः टेलिग्राम् समूहे ते निश्चयेन टेलिग्राम् समूहे प्रविशन्तु। इतः भवन्तः प्रश्नानां सूची प्राप्स्यन्ति, पुनश्च क्वश्चन् बेङ्क् प्राप्स्यन्ति, इतोपि PDF आदिकमपि भवन्तः इतः एव प्राप्स्यन्ति एव। आगच्छामः प्रारम्भिकसमये केचन प्रश्नाः सन्ति तान् आलोचनां कुर्मः। अत्र प्रथमप्रश्नः अस्ति, स्वविचारान् बोधगम्यान् कर्तुं शिक्षकः किं करोति? प्रश्नं यदि भवन्तः एकवारं सम्यक् रूपेण अवगच्छन्ति नाम सम्पूर्णम् उत्तरं भवन्तः सम्यक् रूपेण प्रदातुम् अर्हन्ति एव। स्वविचारान् बोधगम्यान् कर्तुं शिक्षकः किं करोति? स्वविचारान् इत्युक्ते स्वस्य चिन्तनं। सः शिक्षकः यत् चिन्तयन्ति अथवा सः शिक्षकः यत् छात्रान् बोधयितुम् इच्छति तदेव सः बोधयति। कथं बोधयिष्यति? छात्रान् एकः शिक्षकः स्वविषयं कथं बोधयिष्यति? विभिन्नप्रश्नान् पृच्छेत्, छात्राणां कृते केवलं प्रश्नं पृच्छति, कक्षां प्रविशति, सः संस्कृतभाषायाः महत्त्वविषये पाठयितुम् इच्छति, किन्तु अत्र सः केवलं छात्रान् प्रश्नान् पृच्छति। तेन सम्भवति वा? न। उदाहरणदृष्टान्तादिकम् अनुसरेत्। उदाहरण इत्यादिद्वारा सः सम्भवति वा? कदाचित् अयं विकल्पः भवितुम् अर्हति। वरिष्ठछात्रैः वाचयेत्। ये उत्तमाः छात्राः वरिष्ठकक्षासु सन्ति तेषां माध्यमेन तैः एव एतत् कार्यं कर्तुम् अर्हति वा? न। कठिनशब्दान् अवलम्ब्य पाठयति। ये कठिनशब्दाः सन्ति तान् दृष्ट्वा पाठयति, तेन सम्भवति वा? न। अत्र पश्यामः चेत् सम्यक् विकल्पः भवति। स्वविचारान् बोधगम्यान् कर्तुं शिक्षकः उदाहरण अथवा दृष्टान्त आदिकम् अनुसरेत्। इदानीं पश्यन्तु, स्वाधीनतायाः अमृतमहोत्सवः चलति, तस्मिन् विषये शिक्षकः पाठयितुम् इच्छति। अतः उदाहरणरूपेण भिन्नभिन्नस्थाने स्वाधीनतासङ्ग्रामिणाम् उदाहरणं दातुम् अर्हति। साम्प्रतिकसमये दृष्टान्तं प्रदर्शयितुम् अर्हति। केन्द्रसर्वकारः किम् उद्घोषणां करोति, स्वाधीनताया अमृत उत्सवे किं किं करणीयम् इत्यादि विषये वक्तुम् अर्हति एव, दृष्टान्तादिकं दातुम् अर्हति। अतः स्वविचारान् बोधगम्यान् कर्तुं शिक्षकः सर्वदा उदाहरण अथवा दृष्टान्त इत्यादिद्वारा एव कर्तुम् अर्हति एव। परवर्ती प्रश्नः अस्ति, प्रक्रियालेखनार्थम् इत्युक्ते प्रोसेस् रैटिङ्ग् अधोलिखितेषु किम् अनुसरणीयं? सम्यक् रूपेण लेखनार्थं कस्य अनुसरणम् अस्माकं करणीयं? शब्दमर्यादा इत्युक्ते उत्तमशब्दान् एव केवलं चयनं कुर्मः। ये शब्दाः उत्तमाः शब्दाः सन्ति तान् केवलं चयनं कुर्मः। ये उत्तमाः शब्दाः सन्ति, यथा साहित्यिकशब्दाः सन्ति, तादृशान् शब्दान् केवलं वयं स्वीकुर्मः, शब्दमर्यादां वयं पश्यामः, सामान्यशब्दानां प्रयोगं न कुर्मः। एषः विकल्पः वा? आलङ्कारिकभाषाप्रयोगः, काव्येषु अलङ्कारशास्त्रेषु यादृशी भाषायाः प्रयोगः भवति तादृश्याः भाषायाः प्रयोगं कुर्मः वा? न। सम्बन्धसूचकसर्वनामप्रयोगः। सम्बन्ध इत्युक्ते नाम बालकाः इति अस्ति, बालकाः इति अस्ति, अतः तेषां पुरतः ते इति सर्वनामस्य प्रयोगं सम्बन्धसूचकसर्वनाम, यथा सम्बन्धः भवेत्, ते बालकाः, एतादृशसर्वनामस्य प्रयोगं कुर्मः वा? विशेषविशेषण अथवा सर्वनामानां प्रयोगं कुर्मः वा? सर्वनामस्य प्रयोगं कृत्वा वयं लेखनकार्यस्य प्रक्रियात्मकलेखनं कुर्मः वा? अथवा विचाराणां समायोजनम्। अत्र सम्यक् विकल्पः भवति, विचाराणां समायोजनं। यदि सम्यक् रूपेण भवन्तः लेखितुम् इच्छन्ति तदर्थं स्वविचारान् तत्र भवन्तः यदि सम्यक् रूपेण योजनं कुर्वन्ति तर्हि तत् सम्भवितुम् अर्हति एव। अतः अत्र सम्मुखचितविकल्पः भवति विचाराणां समायोजनम् इति। प्रक्रियात्मकलेखनम् इत्युक्ते विचाराणां समायोजनं। यदि सम्यक् रूपेण वयम् अस्माकं विचारान् यदि तत्र उपस्थापयामः तेन अस्माकं लेखनस्य वृत्तिः भवति एव। परवर्ती प्रश्नः अस्ति, छात्राणां समस्याः निवारणे शिक्षकः मुख्यरूपेण किं प्रदर्शयेयुः? छात्राः समस्या मध्ये सन्ति, छात्राणां कुत्र समस्या अस्ति, समस्यायाः निवारणार्थं
शिक्षक मुख्यरूपेण किं प्रदर्शयति, शिक्षक मुख्यरूपेण किं करिष्यति, ज्ञानं दर्शयिष्यति, दक्षतां करिष्यति, कौशलस्य आचरणं करिष्यति अथवा किमपि न करिष्यति। भाषाक्षेत्रे अस्ति, अतः अत्र समुचितविकल्पः भवति। यदि छात्राणां समस्या भवति तत्र शिक्षकस्य सर्टिफिकेट् अथवा स्वस्य ज्ञानस्य आवश्यकता न भवत्येव। यथा अहं स्वयं दृष्टवान्, एकस्मिन् DAV इति संस्था एकवारम् आहूतवान् एव तेषां शिक्षकाणां चयनार्थमेव। बहु ज्ञानीजनाः आगतवन्तः आसन्। तेषु तु एकः आसीत् एव सम्पूर्णसमासविषये एव PhD कृतवान् एव। तेषां फैल् एव आसीत्, अहं तत् दृष्टवान् एव। अनन्तरम् अहं स्वयं लज्जाम् अनुभूतवान्। ते तु बहु विज्ञाः सन्ति, अहं तु सामान्यः अस्मि एव, कथम् एतेषां चयनं करोमि इति। किन्तु यदा आहूतवान् तदा तेषां सविधे केवलं प्रमाणपत्रमासीत्, न तु ज्ञानमासीत्। कथनस्य अभिप्रायः भवति तद्वदेव छात्राः अस्माकं छात्राणां समस्या भवति व्याकरणविषये एव, कारकविषये। किन्तु अस्माकं सविधे वयं कारकविषये PhD कृतवन्तः। किं तेन छात्राणां PhD ज्ञानद्वारा किं छात्राणां वयं समस्या समाधानं कर्तुं शक्नुमः वा अस्माकं ज्ञानद्वारा? न। दक्षता बहु दक्ष अस्मि अहं शिक्षाक्षेत्रे बहु पुरातनः अस्मि, मम दक्षता अधिकम् अस्ति। किं तेन छात्राणां समस्या समाधानं भवितुम् अर्हति वा? न, तेनापि न भवति। अहं बहु दक्षः अस्मि, वृद्धः अभवम् एव, संस्कृतं पाठयित्वा मम केशाः अपि धवलवर्णः अभवन्। किम् अनेन किं दक्षताद्वारा किं छात्राणां समस्या समाधानं भवितुम् अर्हति वा? न। तदर्थं किं करणीयं? कौशलं करणीयं। छात्राणां कुत्र समस्या अस्ति तद् ज्ञात्वा तस्य निवारणं करणीयम् एव। अतः अत्र समुचितविकल्पं भवति कौशलम् इति। परवर्ती प्रश्नं प्रति गच्छामः। लेखनम् अस्ति डेस् न तु डेस्। लेखनम् एका का अस्ति न तु किम् अस्ति। लेखनम् एका प्रक्रिया अस्ति न तु फलं। सम्यक् विकल्पं यदि पश्यामः चेत् लेखनम् एका क्या अस्ति? प्रक्रिया अस्ति, न तु फलं भवति। लेखनद्वारा वयं कस्यचित् लेखनस्माकम् एका प्रक्रिया भवति, तेन वयं ज्ञातुं न पारयामः स ज्ञानी अस्ति अथवा गुणी अस्ति इति। कश्चन परीक्षामध्ये वयं पश्यामः, केचन स्वयं परिश्रमं कृत्वा आगच्छन्ति, केचन अन्यस्य परिश्रमस्य फलं प्राप्नुवन्ति। अतः वक्तुं न शक्नुमः यत् लेखनम् एका का अस्ति, लेखनद्वारा वयं फलं प्राप्नुमः इति वक्तुं न शक्नुमः एव। अतः अत्र समुचितविकल्पः भवति लेखने एका प्रक्रिया अस्ति, एका प्रक्रिया अस्ति अस्माकं शिक्षणकौशले अथवा मूल्याङ्कनक्षेत्रे एका प्रक्रिया एषा अस्ति, न तु फलं, रिजल्ट् इति वक्तुं न शक्नुमः। अतः अन्यत्र विकल्पः न भवितुम् अर्हति। हस्ताक्षरस्य अभ्यासार्थम् अपि लेखनं भवितुम् अर्हति, किन्तु हस्ताक्षर अभ्यासं लेखनम् इति नियमः नास्ति। अतः सम्यक् विकल्पः यदि पश्यामः चेत् लेखनम् एका प्रक्रिया अस्ति, न तु फलम् इति। परवर्ती प्रश्नः अस्ति, अयं कश्चन अधिगम उपागमः। अधिगम उपागम इति अत्र प्रश्नम् अस्ति एव, पश्यन्तु। अयं कञ्चन अधिगम उपागमः, सम्यक् उत्तरं किं भवितुम् अर्हति भवन्तः वक्तुं शक्नुवन्ति एव। ज्ञानम् अथवा अनुकरणं, लेखनम्, अभिरुचि, एतेषु चतुर्षु विकल्पेषु किं सम्यक् विकल्पः भवितुम् अर्हति भवन्तः वक्तुं शक्नुवन्ति एव। अयं कश्चन अधिगम उपागम। अधिगम इत्युक्ते किं भवन्तः ज्ञातवन्तः एव। अधिगम इत्युक्ते भवति मुख्यरूपेण विषय अवबोधः इति। यदा सः विषयम् अवगच्छेत् तदा एव वयं तस्य अधिगमः अभवत् इति वक्तुं शक्नुमः एव। अतः एतेषु किं तत्र अधिगम उपागमः अस्ति, उपायः अस्ति इति प्रश्नं करोति। अयं कश्चन अधिगम उपायः, ज्ञानम् अनुकरणं, लेखनम्, अभिरुचि। पश्यन्तु, ज्ञानं किं भवति? अधिग्रहणं भवति। विषयं वयं ग्रहणं कुर्मः, अतः ज्ञानद्वारा वयम् अस्माकं विषयस्य अधिग्रहणं भवति। अतः अधिगम इत्युक्ते, अधिगम इति शब्दस्य अर्थम् अवगच्छन्तु, सम्पूर्णरूपेण परिष्करणम् इति। विषयग्रहणं भवति, तदेव ज्ञानम् अस्ति। अतः ज्ञानं न भवति। अनुकरणद्वारा भाषा अर्जनं भवति, न तु अधिगमः। अधिग्रहणं भवति, न तु अधिगमः भवति। अतः द्वितीयविकल्पमपि अशुद्धं। परवर्ती समये अस्ति लेखनं। लेखनद्वारा वयं प्रकाशनं कुर्मः, अस्माकं कदाचित् वक्तुं शक्नुमः, किन्तु अधिगमः न भवति एव। अतः सम्यक् विकल्पः अत्र भवति अभिरुचि इति। अभिरुचि इत्युक्ते अस्माकं रुचिः यत्र अस्ति, इत्युक्ते वयं विषयम् अवगच्छामः, तदनुगुणम् अस्माकं रुचिः अपि वर्धते। अतः सम्यक् विकल्पः अत्र भवति अभिरुचि इति। परवर्ती प्रश्नं प्रति गच्छामः। छात्राणां लेखनकौशलस्य आकलनार्थं शिक्षिका प्रमुखतया ध्यानं दद्यात्। छात्राः कथं लिखन्ति तस्य मूल्याङ्कनार्थं शिक्षिका प्रमुखरूपेण कुत्र ध्यानं ददाति? अलङ्कारिकभाषाप्रयोगोपरि, शुद्धवर्तन्यां, व्याकरणदृष्ट्या शुद्धवाक्यरचनायाम्, अथवा विचाराणाम् अभिव्यक्तौ।
समुचितम् उत्तरं ये जानन्ति, समीचीनम् उत्तरं ये जानन्ति ते वक्तुम् अर्हन्ति एव। छात्राणां लेखनकौशलस्य आकलनार्थं शिक्षिका प्रमुखतया कुत्र ध्यानं ददाति? यदि पश्यामः चेत् अलङ्कारिकभाषायाः प्रयोगोपरि शिक्षकः कदापि ध्यानं न ददाति। यदि लेखनकौशलस्य आकलनं कर्तुम् इच्छति तदर्थं सः तस्य भाषा कीदृशी अस्ति तस्मिन् विषये यदि वयं पश्यामः चेत् तेन अस्माकं लाभः न भवति। तस्य लेखनकौशलं तस्य भाषाशुद्धता कियत् अस्ति इत्यादि विषये द्रष्टव्यम्। अलङ्कारिकभाषा इत्युक्ते उपयुक्तसर्वनामपदस्य प्रयोगं करोति अथवा न करोति, बहु सन्धियुक्तशब्दानां समासयुक्तपदानां प्रयोगं भवति वा न भवति, एतेषु विषयेषु न ध्यानं दद्यात्। अतः प्रथमविकल्पः नास्ति। शुद्धवर्तनी कदाचित् भवितुमर्हति, किन्तु शुद्धवर्तनीविषये केवलं पश्यति चेत् तत्र भावमपि न भवेत् कदाचित्। अतः शुद्धवर्तनमपि वयं त्यक्तुं शक्नुमः। व्याकरणदृष्ट्या शुद्धवाक्यरचना एतदपि अस्ति अथवा नास्ति एतदपि ध्यानं दद्यात्। किन्तु प्रमुखरूपेण पश्यामः चेत् विचाराणाम् अभिव्यक्ति, स स्वस्य चिन्तनं कथं स प्रकटनं करोति एतत् प्रमुखम् एव भवेत् एव। पश्यन्तु, भिन्नभिन्नसमये उदाहरणमेकं वदामि। भिन्नभिन्नसमये बहवः साहित्यिकाः सन्ति एव। यथा ओडिया मध्ये पश्यन्तु, सारलदासः अस्ति, फकीरमोहनः अस्ति, नैकाः साहित्यिकाः सन्ति एव। यदि पश्यामः चेत् बहवः साहित्यिकाः सन्ति, तथापि तेषु साहित्यिकेषु केवलं केचनैव प्रसिद्धाः किमर्थं भवन्ति? यदि अहम् अत्र वदामि चेत् भवन्तः कामेण्ट् बाक्स् मध्ये लिखन्तु ओडिया साहित्यिकानां नामानि, चेत् अधिकाधिक 5 अथवा 6 अधिकाधिक 7 8 भविष्यति एव, ततोधिकं न भविष्यति। किं वा ततोधिकाः न सन्ति वा? सन्ति, किन्तु तेषाम् अलङ्कारिकभाषायाः प्रयोगं कृतवन्तः, शुद्धवर्तन्याः प्रयोगं कृतवन्तः, व्याकरणदृष्ट्या अपि शुद्धवाक्यरचनमपि कृतवन्तः, किन्तु दुःखस्य विषयः भवति विचारान् ते सम्यक् रूपेण न प्रकटितवन्तः, विचारान् ते सम्यक् रूपेण तत्र न उपस्थापितवन्तः। यस्मात् कारणात् छात्राः नाम अग्रे तेषां ग्रन्थस्य प्रकाशनं सम्यक्तया न अभवत् एव। अतः वक्तुं शक्नुमः एव विचाराणाम् अभिव्यक्तिः इति। परवर्ती प्रश्नः अस्ति, आगमनविधेः प्रयोगः भवति। आगमनविधेः प्रयोगः कुत्र भवति? भाषाशिक्षणे, इतिहासशिक्षणे, व्याकरणशिक्षणे, काव्यशिक्षणे। तत्तु जानन्ति एव, भाषाशिक्षणे तु विधिकौशलानां प्रयोगः भवति, न तु विधीनाम्। अतः प्रथमविकल्पः नास्ति। इतिहासशिक्षणे अपि न भवति, अतः सम्यक् विकल्पः अत्र भवति व्याकरणशिक्षणे इति। यदा वयं व्याकरणशिक्षां दद्मः तस्मिन् समये किं भवति? विधिद्वयं भवति। एकमस्ति आगमनविधिः, अन्यमेकमस्ति निगमनविधिः। अतः व्याकरणशिक्षणक्षेत्रे एव आगमनविधेः प्रयोगः भवति। काव्यशिक्षणे अन्वयपद्धत्याः एव प्रयोगः भवति, अथवा अन्वयविधिः। अन्वयविधिः द्विविधं भवति, एकमस्ति दण्डान्वयः, अन्यमेकमस्ति खण्डान्वयः। अतः समीचीने अत्र विकल्पः किं भवति? आगमनविधेः प्रयोगः कुत्र भवति? व्याकरणशिक्षणक्षेत्रे एव आगमनविधेः प्रयोगः भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। पठनपूर्वकार्याणि सन्ति। पठनात् पूर्वं कीदृशानि कार्याणि अस्माकं करणीयानि? कठिनशब्दानाम् अर्थसूचनं, पाठे प्रयुक्तानां व्याकरणनियमानां व्याख्यानं, विद्यार्थीनां पठन अवबोधस्य आकलनं, पाठसम्बन्धस्य पूर्वज्ञानस्य उद्बोधनेन सह छात्राणां सज्जीकरणं। समीचीनम् उत्तरं ये जानन्ति ते वक्तुम् अर्हन्ति एव। पठनपूर्वकार्याणि कानि सन्ति इति। पठनपूर्वकार्याणि कानि कानि भवन्ति पश्यामः चेत् तत्र पठनपूर्वकार्याणि अस्माकं पाठसम्बन्धस्य पूर्वज्ञानस्य उद्बोधनेन सह छात्राणां सज्जीकरणम् इति। समुचितविकल्पः भवति पाठसम्बन्धस्य पूर्वज्ञानस्य उद्बोधनेन सह छात्राणां सज्जीकरणम्। इत्युक्ते वक्तुं शक्नुमः अधीति अथवा पूर्वज्ञानम् इति। छात्राः कियत् जानन्ति तस्मिन् विषये एव किञ्चित् पाठनात् पूर्वं यदि प्रश्नः यदि भवान् पृच्छति तेन एव एतत् बहु सम्यक् एव भवति एव। इत्युक्ते तदेव भवति प्रस्तावनकौशलं। प्रस्तावना इत्युक्ते विषयपाठनात् पूर्वं किञ्चित् नूतनविषयस्य पुरातनविषये चर्चा, नूतनविषये सामान्य उदाहरणमेव। परवर्ती प्रश्नं प्रति गच्छामः। पाठ्ययोजना निर्माणम् आवश्यकं, दण्डं दद्यात्, अन्य प्रष्टव्य, कारणम् अन्वेषणीयं। पाठ्ययोजना किमर्थं वयं निर्माणं कुर्मः? पश्यामः चेत् अत्र समीचीनविकल्पः भवति आवश्यकम् इति। पाठ्ययोजनायाः निर्माणस्य आवश्यकता भवति एव। तत्र वयं वक्तुं शक्नुमः नाम प्रस्तावनामध्ये कीदृशाः प्रश्नाः भविष्यन्ति, भिन्नभिन्नरूपेण तत्र विषयाः सन्ति एव। पाठ्ययोजना तदर्थम् आवश्यकम् एव भवति एव। दण्डं यदि पाठ्ययोजना न करोति चेत् तत्र प्रधानाचार्यः दण्डं दास्यति, तदर्थं निर्माणं कुर्मः वा न? अन्य पृच्छन्ति किमर्थं भवान् पाठ्ययोजना न निर्मितवान्, तदर्थमपि न करणीयं, कारणम् अन्वेषणमपि न भवति, सम्यक् भवति एव, आवश्यकम् अस्ति एव। पूर्वं वयं कक्षां प्रति गत्वा अथवा अस्माकं कक्षामध्ये के कष्टशब्दाः वयं
पृच्छामः नाम अस्माकं के कष्टशब्दाः भविष्यन्ति अथवा के प्रश्नाः अपि भविष्यन्ति एतादृशः तत्र एव पाठ्ययोजनामध्ये अस्माकं भवति। अतः पाठ्ययोजना निश्चयेन निर्माणनीया एव। परवर्ती प्रश्नं प्रति गच्छामः। भारतस्य संविधानस्य अष्टम्यां सूच्यां वर्तमानकाले कति भाषाः विद्यन्ते? अहं विगतदिने अपि उक्तवान् एव गूगल् मीट् मध्ये अस्माकं संविधानस्य अष्टमसूचीमध्ये यदि वर्तमानसमये पश्यामः चेत् कति भाषाः सन्ति इत्युक्ते 22 भाषाः सन्ति। अस्माकं भारतस्य संविधानस्य अष्टमसूचीमध्ये कदाचित् प्रश्नः अपि भवितुम् अर्हति कति भाषाः सन्ति इत्युक्ते 22 भाषाः सन्ति। वर्तमानकाले नाम भाषाणां राजभाषा अधिनियम 1966-67 अनुगुणं भारते 22 अष्टमसूच्यां वर्तमानसमये 22 भाषाः सन्ति। ते च वर्तन्ते एव के ते इत्युक्ते अत्र प्रारम्भिकसमये कश्मीरी भाषा, सिन्धी भाषा, पञ्जाबी भाषा, हिंदी भाषा, बंगाली भाषा, असमिया भाषा, ओडिया भाषा, गुजराती भाषा, मराठी, कन्नड़ भाषा, तेलुगु भाषा, तमिल भाषा, मलयालम भाषा, उर्दू भाषा, संस्कृत भाषा, नेपाली भाषा, मणिपुरी भाषा, कोंकणी भाषा, संथाली भाषा, बोडो भाषा, डोगरी भाषा, मैथिली भाषा एवं प्रकारेण 22 भाषाः सन्ति एव। एतस्य PDF 22 भाषाणां सूची अपि अहं तद् टेलिग्राम समये प्रेषयामि। यदि एतावत्पर्यन्तं भवन्तः टेलिग्राम समये न सन्ति चेत् शीघ्रातिशीघ्रमेव तत्र प्रविशन्तु एव। परवर्ती प्रश्नं प्रति गच्छामः। शिक्षकः स्वशिक्षणस्य मूल्याङ्कनाय छात्रेभ्यः किं प्रददाति? अत्र किं प्रश्नमेकवारम् अवगच्छन्तु। शिक्षकः अस्ति, सः शिक्षकः कथं पाठितवान्, तस्य शिक्षणशैली कीदृशी आसीत्, एतस्य मूल्याङ्कनार्थं स यावत् पाठितवान् तावत् छात्राणाम् अवगमनम् अभवत् अथवा न, एतत् सर्वं ज्ञातुं शिक्षकः किं करोति, छात्रेभ्यः किं प्रददाति, किं ददाति? गृहकार्यं, पठनकार्यं, भ्रमणकार्यं, श्रवणकार्यं। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। शिक्षकः स्वशिक्षणस्य मूल्याङ्कनाय छात्रेभ्यः किं प्रददाति? सम्यक् उत्तरम् अत्र भवति गृहकार्यम् इति। शिक्षकः स्वशिक्षणस्य मूल्याङ्कनाय छात्रेभ्यः गृहकार्यम् एव ददाति। अनेन छात्रः यावत् जानाति तावदेव सः लिखित्वा आगच्छति। अनेन शिक्षकः ज्ञातुं पारयति तस्य शिक्षणं कियत् फलप्रदम् अभवत् इति। अतः अत्र सम्यक् विकल्पं भवति गृहकार्यं। गृहकार्यं वयं किमर्थं प्राप्नुमः इत्युक्ते शिक्षकस्य मूल्याङ्कनं गृहकार्ये भवति, पुनः छात्राणां मूल्याङ्कनं भवति। छात्रः विषयं कियत् अधीतवान् अथवा कियत् अवगतवान् तद् ज्ञातुं, शिक्षकस्य पठनशैली कियत् सम्यक् आसीत् तद् ज्ञातुम्। अतः सम्यक् विकल्पः अत्र भवति गृहकार्यम् इति। परवर्ती प्रश्नं प्रति गच्छामः। छात्रैः विभिन्नपरिस्थितीनाम् अवस्थाम् अनुगुणं कारयित्वा शिक्षिका कक्षायाम् अकृत्रिमसंवादम् अवसरम् उपस्थापयति। अनन्तरं तस्याः अवस्थानुकृते काश्चन अनुरूपनियमान् आहरति, तान् च नियमान् व्यवहृत्य पुनरभ्यां कारयति, एवं सा पाठयति। एतादृशी पाठनप्रक्रिया कीदृशी अस्ति इति प्रश्नं करोति एव। निर्देशात्मक व्याकरणं, पृथक्तया व्याकरणम् अथवा संदर्भव्याकरणम् अथवा निगमनविधि इति। अत्र प्रश्नमेकवारम् अवगच्छन्तु। अत्र किं वदति नाम एकः शिक्षिका किं करोति, प्रारम्भिकसमये अवस्थान् अनुकृत्य नाम स्थितिं दृष्ट्वा अकृत्रिमसम्भाषणम् इत्युक्ते सम्भाषणं कारयति एव। अनन्तरं अनुरूपनियमान् आहरति, परवर्ती समये नियमानां विषये तत्र वदति एव। तान् च नियमान् व्यवहारं कृत्वा पुनः किञ्चित् पाठयति। एवं पाठनस्य ता प्रक्रिया का अस्ति? निर्देशात्मकव्याकरणं, पृथक्तया व्याकरणम् अथवा सन्दर्भव्याकरणम् अथवा निगमनविधि इति। समीचीनं विकल्पं यद् भवति तद् भवन्तः वक्तुम् अर्हन्ति एव। अत्र समीचीनं विकल्पं किम् अस्ति इति क्षणमेकम्। अत्र पश्यामः चेत् समीचीनम् उत्तरं भवति ससन्दर्भव्याकरणम् इति। अत्र समीचीनम् उत्तरं किम् अस्ति? ससन्दर्भव्याकरणम् इति। किमर्थं पश्यन्तु उत्तरम् एक सम्यक् रूपेण अवगच्छन्तु। एका शिक्षिका अस्ति, सा किं करोति, विषयः तत्र अस्ति एकं मातृभक्तचाणक्य इति। मातृभक्तचाणक्यविषयं यदा सः पाठयति तस्मिन् समये सः किं करोति, तत्रापि इतोपि मुख्यं लक्ष्यं किम् अस्ति नाम भविष्यकालपाठनम् इति। तदर्थं शिक्षिका किं करोति, चाणक्यस्य नाटकं तत्र उपस्थापयति। नाटकस्य उपस्थापनात् परम् अनुक्षणमेव सः तत्र व्यवहृत भविष्यकालसम्बन्धे अपि सः तत्र सूचयति।
अतः अत्र समुचितविकल्पः भवति ससन्दर्भव्याकरणम् इति। परवर्ती प्रश्नं प्रति गच्छामः। पठने दुर्बलछात्राणां कृते कीदृशं शिक्षणं प्रदीयते? ये छात्राः पठने दुर्बलाः सन्ति तेषां कृते वयं किं कर्तुं शक्नुमः? गद्यशिक्षणं, पद्यशिक्षणम्, उपचारात्मकशिक्षणम् अथवा कथाशिक्षणं? समीचीनम् उत्तरम् अत्र किं भवितुम् अर्हति भवन्तः वक्तुं शक्नुवन्ति एव। पठने दुर्बलछात्राणां कृते कीदृशं शिक्षणं प्रदीयते? अत्र पश्यामः चेत् समीचीनं विकल्पं भवति उपचारात्मकशिक्षणं। यः छात्रः यत्र कुत्रापि दुर्बलं भवतु तस्य कृते एकः एव मार्गः अस्ति, सः भवति उपचारात्मकः एव। उपचारात्मककौशलस्य प्रयोगं कृत्वा भिन्नभिन्न तत्र प्रविधयः सन्ति, विधयः सन्ति, तेन छात्राणामेव समस्याः समाधानं कर्तुं वयं शक्नुमः एव। किन्तु दुर्बलछात्राणां कृते यः पठने दुर्बलः इति नास्ति, लेखने दुर्बलः भवतु, श्रवणे दुर्बलः भवतु, यत्र कुत्रापि दुर्बलः भवतु, दुर्बलछात्राणां कृते नाम कीदृशं शिक्षणम् आवश्यकम् इत्युक्ते उपचारात्मकशिक्षणमेव आवश्यकं भवति। परवर्ती प्रश्नः अस्ति। एकः भाषा अध्यापकः सर्वेषां छात्राणाम् अधिगमशैलीनाम् आवश्यकतां समायोजितुं शक्नोति। एकः भाषा अध्यापकः अस्ति, सर्वेषां छात्राणाम् अधिगमशैलीनाम् आवश्यकतां समायोजितुं शक्नोति। कथं समायोजितुं शक्नोति? प्रत्येकं शब्दं पाठयित्वा अनुवादं कृत्वा अनन्तरं च पाठस्य पुनरावृत्तिं कृत्वा अत्र प्रश्नम् एकवारम् अवगच्छन्तु, एकवारं सम्यक् रूपेण। अधिगमशैली इत्युक्ते छात्राणां बोधनशक्तिः कथं समानरूपेण स ज्ञातुं शक्नोति। तदर्थम् एकं विषयं पठति अथवा प्रत्येकं शब्दं स पठति, तस्य अनुवादं कृत्वा पुनरावृत्तिं करोति, प्रतिदिनं छात्राणाम् आकलनं करोति, छात्राः कथं पठन्ति तस्य आकलनं कृत्वा केवलम् अध्यापनार्थं न अपि तु नृत्ये, वाद्ये, क्रीडायां, चित्राङ्कन कक्षायां च भागं गृहीत्वा छात्रेभ्यः प्रेरयित्वा अथवा विभिन्नानां शिक्षणविधीनां पद्धतीनां च प्रयोगं कृत्वा विभिन्नछात्राणाम् आवश्यकता अनुसारं विभिन्न आकलन उपायैः। पश्यामः चेत् अत्र समीचीनविकल्पः भवति चतुर्थविकल्पः एव। चतुर्थविकल्पे समीचीनं भवति। छात्राणाम् अधिगमशैली, छात्राणां कुत्र रुचिः अस्ति अथवा तेषां नियोजनं कुत्र अस्ति। प्रश्नम् एवम् अस्ति, छात्राणाम् अधिगमदृष्ट्या सर्वे छात्राः न समानाः भवन्ति। कः छात्रः क्रीडने इच्छुकः भवति, कः छात्रः गाने इच्छुकः भवति। अतः तदनुगुणम् अस्माकं कार्यं करणीयमेव। छात्राणाम् अधिगमशैलीदृष्ट्या वयं तेषां नियोजनं करणीयमेव। अतः विभिन्नशिक्षणविधीनां पद्धतीनां च प्रयोगं कुर्मः। शिक्षणविधेः प्रयोगं कुर्मः, प्रत्यक्षपद्धतिः भवतु, परोक्षपद्धतिः, अन्वयपद्धतिः, भण्डारकरपद्धतिः, एतेषां पद्धतीनां प्रयोगं कुर्मः। पुनश्च तेषाम् आवश्यकता अनुगुणं कस्यचित् छात्रस्य इच्छा अस्ति नृत्ये एव, अधिकं तस्य पाठने ध्यानं न दद्मः, तं नृत्यक्षेत्रे प्रेरयामः। अतः समुचितविकल्पः भवति एव चतुर्थविकल्पः एव। परवर्ती प्रश्नं प्रति गच्छामः। दृश्यसहायकसाधनेन कस्य उपयोगः विद्यते? दृश्यसहायकरूपेण कस्य उपयोगः अधिकाधिकः भवति? शुद्धलेखनस्य, उच्चारणस्य उभयोः केवलं पठनं। दृश्यसहायक अत्र कः आगच्छति? पश्यामः चेत् पश्यन्तु एकवारं विकल्पान्। शुद्धलेखनम् उच्चारणस्य उभयोः कदापि न भवितुम् अर्हति। यतोहि दृश्यसहायकसाधनमस्ति, दृश्यं येन वयं पश्यामः, नेत्रेण पश्यामः। अतः दृश्यसहायकसाधनस्य साधनक्षेत्रे अत्र अस्माकं किं भवति, उच्चारणं तु कदापि न आगच्छति। अतः उच्चारणं न भवितुम् अर्हति। उच्चारणं न भवितुम् अर्हति, तो उभयोः अपि भवितुं न अर्हति। अवगच्छन्ति, एकवारं विकल्पान् अवगच्छन्ति चेत् सर्वं सम्भवति एव, सरलतया एव। परवर्ती समयः अस्ति विकल्पद्वयं केवलम् इदानीम् अवशिष्टं भवति। एकम् अस्ति एव शुद्धलेखनम् अथवा केवलं पठनम्। अत्र समीचीनम् उत्तरं किं भवति भवन्तः वक्तुम् अर्हन्ति एव। अत्र समीचीनं विकल्पः किं भवितुम् अर्हति, शुद्धलेखनम् अथवा केवलं पठनं। परवर्ती प्रश्नः अस्ति, भाषा अधिगमे सामाजिकवार्ताविनिमयः महत्त्वपूर्णा भूमिका भजते। नाम वार्ताविनिमयार्थं भाषा अधिगमे सामाजिक क्षेत्रे महत्त्वपूर्णभूमिका का स्वीकरोति? इयम् उक्तिः कस्य एव इत्युक्ते अत्र प्रश्नं करोति उक्तिसम्पर्के एव, थ्योरी सम्पर्के प्रश्नः अस्ति। भाषा अधिगमे सामाजिकवार्ताविनिमयार्थं महत्त्वपूर्णभूमिका भाषां स्वीकरोति इति उक्तिः कस्य अस्ति? चॉम्स्की, पियाजे, वायगोस्की, स्किनर। थ्योरी सम्पर्के प्रश्नः अस्ति, अतः सम्यक् विकल्पः अत्र अस्ति वायगोस्की महोदयस्य एव उक्तिः अस्ति। भाषा अधिगमार्थम् अथवा सामाजिकवार्ताविनिमयार्थं महत्त्वपूर्णभूमिकाम् अस्ति एव भाषायाः, एषा उक्तिः भवति एव वायगोस्की महोदयस्य एव। परवर्ती प्रश्नं प्रति गच्छामः। व्याकरण अनुवादविधेः प्रवर्तकः कः? व्याकरण अनुवादपद्धत्याः नाम प्रवर्तकः कः अस्ति?
पश्यामः चेत् अत्र समुचितविकल्पः भवति डॉक्टर रामकृष्णगोपालभण्डारकरः इति। पूर्वम् एषा पद्धतिः पाश्चात्यदेशेषु आरम्भः अभवत्, किन्तु परवर्ती समये एतस्य प्रयोगः भारतवर्षे अपि भवति। एतस्य प्रयोगः 1857 तमे वर्षे एव डॉक्टर गोपालकृष्णभण्डारकर महोदयः एव करोति एव। यतोहि सः एतस्य पद्धत्याः एव प्रारम्भं करोति भारतवर्षे, अतः तस्य नाम्ना एव एषा पद्धतिः भारते प्रचलति एव। अन्यथा एतत् पूर्वम् एतस्य नाम किम् आसीत्, ट्रान्स्लेशन् मेथड् इति। परवर्ती समये यतोहि एकः भारतीय एतस्य प्रारम्भं करोति, भारते प्रचालयति, अतः तस्य नाम्ना एव एतस्य नाम परिवर्तनं भवति, भण्डारकरपद्धतिः इति। राधाकृष्णन् इति तु नास्ति एव, तस्मिन् समये तस्य जन्म अपि न अभवत्। फायोड् इति तु न जानामि। प्रोफेसर् VP वकील् महोदय प्रत्यक्षपद्धत्याः एव प्रारम्भं करोति, अतः अयं विकल्पः अपि अशुद्धं भवति। सम्यक् विकल्पः अस्ति डॉक्टर रामकृष्णगोपालभण्डारकरः इति। परवर्ती प्रश्नं प्रति गच्छामः। 18 प्रश्नः अस्ति, सम्भाषणकौशले अत्यन्तं महत्त्वपूर्णम् अस्ति। सम्भाषणक्षेत्रे अत्यन्तं महत्त्वपूर्णं किम् अस्ति? स्पष्टशुद्धम् उच्चारणम् आवश्यकमस्ति, एतत् कदाचित् स्पष्टरूपेण उच्चारणं, शुद्धरूपेण उच्चारणं, सन्दर्भानुसारं परिस्थिति अनुसारं च कथनं। सम्भाषणक्षेत्रे इतोपि एकम् आवश्यकमस्ति, किं? सन्दर्भानुगुणं परिस्थिति अनुगुणं वक्तव्यम्, एतदपि आवश्यकमस्ति। सत्यम्, एतदपि महत्त्वपूर्णं भवत्येव। मृदुभाषणं सन्निशने वक्तव्यम्, एतदपि आवश्यकमस्ति। आलङ्कारिकभाषाप्रयोगः एतदपि आवश्यकमस्ति। तर्हि सम्यक् उत्तरं किं भवति? प्रायः सर्वे समानाः अस्ति। अत्र प्रश्नम् एकवारं पश्यन्तु। सम्भाषणकौशले अत्यन्तं महत्त्वपूर्णम्, इमे सर्वे महत्त्वपूर्णं भवति। भाषामध्ये स्पष्टता शुद्धता भवेत्, आवश्यकमस्ति, किन्तु स्पष्टता शुद्धता भाषामध्ये भवति अथवा न भवतु, किन्तु सम्भाषणक्षेत्रे चलिष्यति। यथा संस्कृते सम्भाषणं भवति, तत्र अशुद्धं भवति। अहं गच्छति इति कश्चन वदति, तथापि तस्य भावं कश्चन अवगच्छति, अतः प्रथमः विकल्पः न भवितुमर्हति। आलङ्कारिकभाषायाः प्रयोगः, चतुर्थ विकल्पः अस्ति आलङ्कारिकभाषायाः प्रयोगः। सम्भाषणक्षेत्रे आलङ्कारिकभाषायाः प्रयोगे एव न भवति, अतः चतुर्थ विकल्पः नास्ति। मृदुभाषणं किञ्चित् वक्तव्यमपि न आवश्यकम्, अतः सम्यक् विकल्पः अस्ति सन्दर्भानुसारं परिस्थिति अनुसारं। सम्भाषणकौशलस्य विकासार्थम् अत्यन्तं महत्त्वपूर्णमस्ति यः सन्दर्भः अस्ति अथवा या परिस्थितिः अस्ति, परिस्थिति अनुसारं भवतु अथवा सन्दर्भानुसारं भवतु, सम्भाषणं करणीयमेव। यदि वदामः अथवा वार्तालापं कुर्मः, तेन छात्राणां प्रगतिः भवितुम् अर्हति एव। अतः सन्दर्भानुसारं परिस्थिति अनुसारं च कथनम् एव भवति अत्यन्तम् आवश्यकमेव। परवर्ती प्रश्नं प्रति गच्छामः। मौखिकपरीक्षायाः भेदः नास्ति। परीक्षणसम्पर्कीय प्रश्नः अस्ति। मौखिकपरीक्षायाः भेदः नास्ति। परीक्षा तु भवन्तः जानन्ति द्विविधा भवति। एका परीक्षा भवति लिखितपरीक्षा, अन्या एका परीक्षा भवति मौखिकपरीक्षा इति। मौखिकपरीक्षा द्विविधा, मौखिकपरीक्षा अपि भिन्नं भिन्नं भवति। एकं भवति शलाकापरीक्षा, अन्य एकं भवति साक्षात्कारः इति। लिखितपरीक्षा अपि द्विविधं भवति, एकं निबन्धात्मक, अन्यम् एकम् अस्ति वस्तुनिष्ठात्मक। अत्र प्रश्नं करोति मौखिकपरीक्षायाः भेदः नास्ति। शलाकापरीक्षा शास्त्रपरीक्षा अपि भवति एव, शास्त्रीयक्षेत्रेषु एतद् दृश्यते एव। भाषणपरीक्षा, अन्यमेकम् अस्ति वस्तुनिष्ठपरीक्षा। अत्र सम्यक् विकल्पः यदि वयं पश्यामः चेत् सम्यक् विकल्पः अत्र भवति वस्तुनिष्ठपरीक्षा इति। यतोहि वस्तुनिष्ठपरीक्षा का कीदृशी परीक्षा अस्ति न, लिखितपरीक्षा अस्ति। लिखनक्षेत्रे एव वस्तुनिष्ठप्रश्नाः आगच्छन्ति एव। तत्र वस्तुनिष्ठमध्ये बहु विकल्पात्मकप्रश्नाः अपि भवन्ति, शुद्धाशुद्धं भवति, सत्यासत्यनिरूपणं भवति। अतः सम्यक् विकल्पः अत्र अस्ति। मौखिकपरीक्षा भेदः नास्ति, इत्युक्ते वस्तुनिष्ठपरीक्षा। अन्य तिस्रा परीक्षा मौखिकपरीक्षया अंश, यथा शलाकापरीक्षा, शास्त्रार्थपरीक्षा, भाषणपरीक्षा। परवर्ती प्रश्नं प्रति गच्छामः। एकस्याः भाषायाः अधिगमसमये छात्रः कां विशिष्टसमस्यान् अनुभवति इति अवगन्तुं शिक्षकः यां परीक्षाम् आयोजयति सा कथ्यते। अत्र प्रश्नं करोति मूल्याङ्कनसम्पर्के एव। भाषायाः अधिगमसमये शिक्षकः एकं विषयं पाठयति, विषयस्य पाठनात् परं छात्रः तस्मिन् स्तरे किं करोति, किञ्चित् कष्टम् अनुभवति। छात्रस्य कष्टम् अनुभवं ज्ञातुं शिक्षकः यादृशी परीक्षायाः आयोजनं करोति। सा परीक्षा का परीक्षा इति पृच्छति एव। यथा छात्रस्य कुत्रचित् संशयः भवति चेत् तस्य संशयस्य निवारणार्थं छात्रः तु स्वयं न वदति मम अत्र संशयः अस्ति इति। अतः तदर्थं शिक्षकस्य किं करणीयं, परीक्षा करणीया एव। अतः छात्रस्य यत्र यत्र समस्या अस्ति, समस्यां ज्ञातुं शिक्षकः या परीक्षायाः आयोजनं करोति सा परीक्षा का अस्ति। पश्यामः चेत् अत्र समीचीनविकल्पः अस्ति निदानात्मकपरीक्षा इति। सम्यक् विकल्पः अस्ति निदानात्मकपरीक्षा।
छात्रस्य समस्यां ज्ञातुं तस्य समाधानार्थं का परीक्षा भवति? निदानात्मकपरीक्षा भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। निश्चित उपचारात्मकप्रश्नः कः? उपचारात्मक तो विषय जानन्ति एव। निश्चितरूपेण उपचारात्मकप्रश्नः कः अस्ति? वस्तुनिष्ठप्रश्नः, अतिलघुत्तरात्मकप्रश्नः, लघुत्तरात्मकप्रश्नः, निबन्धात्मकप्रश्नः। समीचीनम् उत्तरं किं भवितुमर्हति वक्तुं शक्नुवन्ति एव। निश्चित उत्तरात्मकप्रश्नः। निश्चित इत्युक्ते एकस्मिन् वाक्ये एव वक्तव्यमेव। तत्र उत्तरस्य परिवर्तनं न भवेत् एव। द्विधा अपि न भवेत् उत्तरम्। अतः तादृशप्रश्नः कीदृशः भवेत् एव। वस्तुनिष्ठप्रश्नः, अतिलघुत्तरात्मकप्रश्नः, लघुत्तरात्मकप्रश्नः अथवा निबन्धात्मकप्रश्नः। अत्र पश्यामः चेत् समुचितविकल्पः भवति वस्तुनिष्ठप्रश्नः इति। यत्र उत्तरं स्थिरमस्ति अत्र परिवर्तनं किमपि न भविष्यति। चतुर्षु विकल्पेषु एव एकम् उत्तरं भवति, तदुपरान्ते किमपि नास्ति। अतः समुचितविकल्पः अत्र किं भवति? वस्तुनिष्ठप्रश्नः इति। अतिलघुत्तरात्मकप्रश्नः न भवति, यत्र छात्राः भिन्नभिन्नरूपेण लेखितुं शक्नुवन्ति, अतः सर्वेषां मूल्याङ्कनकरणे कष्टं भवति। लघुत्तरात्मकप्रश्नः अपि भिन्नं भिन्नं उत्तरं लिखन्ति, अत्रापि समस्या अस्ति। निबन्धात्मकप्रश्ने अपि समस्या अस्ति। अतः सम्यक् विकल्पः अत्र किम् अस्ति? वस्तुनिष्ठपरीक्षा एव। वस्तुनिष्ठपरीक्षाद्वारा वयं निश्चित उत्तरात्मकप्रश्नं उत्तरम् एव प्राप्नुमः एव। परवर्ती प्रश्नं प्रति गच्छामः। संविभाग पोर्ट्फोलियो विषये का उक्ति समीचीना? एतेन लेखनाभ्यासः वर्धते। पोर्ट्फोलियो द्वारा छात्राणां लेखनस्य वृद्धिः भवति वा? छात्राणां कृतीनां सङ्ग्रहं तः सुरक्षिता स्थापनम् एतस्य प्रमुखं प्रयोजनं। पोर्ट्फोलियो द्वारा नाम छात्राणां कृतीनां सङ्ग्रहम् इत्युक्ते छात्राः यत्किमपि कृतवन्तः, परीक्षां दत्तवन्तः अथवा किमपि कार्यक्रमः अभवत्, सम्भाषणाभ्यासः अथवा यत्किमपि अभवत्, तस्य कृतीनां सङ्ग्रहः तत् सुरक्षितम्। एतदेव एतस्य प्रधानं लक्ष्यं वा? न, एतदपि न भवति। पोर्ट्फोलियो द्वारा छात्राणां लेखनाभ्यासः न वर्धते, पुनश्च तस्य एतदपि कृतीनां सङ्ग्रहः सुरक्षितम् अपि तस्य प्रमुखं प्रयोजनं नास्ति। एतेन शिक्षकस्य समयस्य सञ्चयः भवति, अपि च छात्राः कार्यरताः तिष्ठन्ति। एतदपि न सम्यक्। पोर्ट्फोलियो कुर्मः चेत् तेन शिक्षकस्य समयस्य सञ्चयः भवति, पुनश्च छात्राः कार्यरताः भवन्ति, तदर्थमपि किमपि कार्यं नास्ति। चतुर्थविकल्पमेव अस्ति। एतेन छात्रस्य क्रमशः प्रगतिविषये शिक्षकस्य बोधे सहायता भवति। पोर्ट्फोलियो द्वारा लघु लघु परीक्षाद्वारा किं भवति? छात्राणां प्रगतिविषये शिक्षकस्य अवबोधनं भवति। तेन छात्रः अवगच्छति, शिक्षकः जानाति एव छात्रस्य कुत्र कुत्र समस्या आसीत्, कुत्र कथं तस्य समाधानं भवति, एतेषु विषयेषु शिक्षकस्य ज्ञानं भवति। अतः सम्यक् विकल्पः अत्र भवति। एतेन छात्रस्य क्रमशः प्रगतिविषये शिक्षकस्य बोधे सहायता भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। शिक्षायाः प्रमुखम् उद्देश्यं किं भवेत्? अस्माकं शिक्षायाः प्रमुखम् उद्देश्यं किं भवेत्? धनोपार्जनं, स्वार्थसाधनं, सर्वाङ्गीणविकासः, सर्वत्र भ्रमणं। शिक्षायाः प्रमुखम् उद्देश्यं कदापि धनोपार्जनम् इति न भवेत् एव। वयं पश्यामः समाजे बहवः तादृशाः सन्ति, शिक्षाम् अर्जयन्ति, परवर्ती समये धनोपार्जनक्षेत्रे एव संलग्नाः भवन्ति एव। अतः धनोपार्जनं छात्राणाम् अथवा विद्यार्थिनां प्रमुखं लक्ष्यं न भवेत् एव। अतः प्रथमविकल्पम् अशुद्धं। द्वितीयविकल्पः अस्ति स्वार्थसाधनं। शिक्षायाः प्रमुख उद्देश्यं स्वस्य स्वार्थसाधनम् अपि न भवति एव। अतः द्वितीयविकल्पमपि अशुद्धमेव। तृतीयविकल्पं पश्यन्तु, सर्वाङ्गीणविकासः। शिक्षाद्वारा छात्राणां सर्वाङ्गीणविकासं लक्ष्यमस्ति वा? सत्यमेव। अतः तृतीयविकल्पं सम्यक् भवति। सर्वत्र भ्रमणं सः अधीतवान्, अतः सर्वत्र गमिष्यति, एतदपि उद्देश्यं नास्ति। अतः शिक्षायाः प्रमुखम् उद्देश्यं किम् अस्ति? छात्राणां सर्वाङ्गीणविकासः इति। छात्राणां विकासः सर्वेषु क्षेत्रेषु कथं भविष्यति? सः गीतगाने सम्यक् भवतु, सः लेखने सम्यक् कार्यं करोतु, सः पुस्तकपठने अपि सम्यक् भवतु। एतत् सर्वमेव अस्माकं शिक्षायाः उद्देश्यमेव भवति। परवर्ती प्रश्नं प्रति गच्छामः। स्वर उच्चारणम् अस्ति विविधता इन्द्रियस्य, ध्वनेः, वायोः, निघातस्य। अत्र समीचीनम् उत्तरं यः जानाति वक्तुम् अर्हति एव। स्वर उच्चारणस्य अथवा शब्द उच्चारणस्य, शब्द तु नास्ति, स्वर उच्चारणमस्ति विविधता। इन्द्रियस्य तत्र कार्यं भवति, अथवा ध्वनेः कार्यं भवति, अथवा वायुः कार्यं भवति, अथवा कस्य कार्यं भवति, अथवा निघातस्य। समीचीनम् उत्तरं यः जानाति वक्तुम् अर्हति एव। स्वर उच्चारणस्य अथवा स्वर उच्चारणम् अस्ति। अत्र पश्यामः चेत् समीचीनविकल्पः भवति अत्र निघातस्य इति। निघात इत्युक्ते घातप्रतिघात। पश्यन्तु, अस्माकं जिह्वा अस्ति। जिह्वा किं करोति? कदाचित् दन्ते घातं ददाति, कुत्रचित् कदाचित् तालुं स्पर्शं करोति, कदाचित् कण्ठतः ध्वनिः आगच्छति। अतः
ध्वनिवायु अर्थं प्रायः समानमेव अस्ति, भिन्नता अत्र नास्ति एव। इन्द्रियस्यापि कार्यं न भवति एव। ध्वनिवायु ध्वनि यत् अस्ति, यदि एकं शब्दं कुर्मः चेत् तद् ध्वनिः भवति एव। वायुमध्ये वायुद्वारा एव ध्वनिः आगच्छति एव। अस्तु, भिन्नम् अस्ति एव। अत्र प्रश्नं किम् अस्ति? स्वर उच्चारणाय कस्य विविधता भवति? तत्र निघातस्य। घात यदि कुत्रचित् वयं क्षणं तिष्ठामः तद् घातः भवति, किन्तु शीघ्रं वदामः चेत् तद् निघातः भवति। अतः स्वर उच्चारणस्य विविधता भवति निघातस्य इति सम्यक् विकल्पः भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। कै अमूर्तवस्तुनः सङ्कल्पना मूर्तिमती भवति? पत्रक्यै, दण्ड्यै, चित्रै, पुस्तकै। अत्र प्रश्नमस्ति, कैः, केन द्वारा अमूर्तवस्तुनः सङ्कल्पना, अमूर्त ये वस्तवः सन्ति तेषां सङ्कल्पना मूर्तिमत् एव भवति। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। पत्रकै, पत्रद्वारा अथवा दण्डद्वारा वयं किं तेषां चित्राणां, तेषां वस्तूनां विषये वक्तुं शक्नुमः वा, अथवा मूर्तिवत् सम्यक्वत् एव, अथवा चित्रद्वारा अथवा पुस्तकद्वारा। समीचीनम् उत्तरं किं भवितुम् अर्हति भवन्तः वक्तुं शक्नुवन्ति एव। एकम् उदाहरणम् अत्र अहं वदामि। अहमेकं शब्दं वदामि, डिम्बः इति। छात्राणां पुरतः डिम्बः इति शब्दम् एकं स्थापयामि। इदानीं छात्रान् पृच्छामि, डिम्बः इति शब्दस्य को अर्थः इति। तत्र छात्राः डिम्ब इति शब्दस्य अर्थं वक्तुं न शक्नुवन्ति, ते न जानन्ति डिम्ब इति शब्दस्य को अर्थः इति। तस्मिन् समये अहं किं करोमि, एकं चित्रमान्यं तेषां पुरतः स्थापयामि एव। चित्रं दृष्ट्वा इदानीं वदन्तु डिम्ब इति शब्दस्य को अर्थः। अतः छात्राः डिम्ब इति शब्दस्य अर्थं वक्तुं न पारयन्ति, किन्तु चित्रं दृष्ट्वा, शिशुचित्रं दृष्ट्वा ते वक्तुं पारयन्ति, हा एतदेकः शिशुः इति, डिम्ब इत्युक्ते शिशुः इति। अतः वक्तुं शक्नुमः अमूर्तवस्तुनः सङ्कल्पना मूर्तिमयी कदा भवति नाम चित्रद्वारा एव वयम् एकम् अमूर्तवस्तुं मूर्तिवत् एव दर्शयामः। परवर्ती प्रश्नः अस्ति, वाणी गृहे अधिकं न वदति किन्तु विद्यालयेषु बहुवार्तालापं करोति। एतत् सूचयति यत् स्वगृहे तस्य नैव रोचते, विद्यालये तस्य विचाराणां स्वीकृतिः लभ्यते, बहुवार्तालापं कर्तुं विद्यालये अवसरः लभ्यते, शिक्षककक्षायाम् अनुशासनविषये लक्ष्यं न ददाति। अत्र सम्यक् विकल्पः किं भवितुम् अर्हति भवन्तः वक्तुं शक्नुवन्ति एव। वाणी नाम्ना एका बालिका अस्ति, या गृहे अधिकं न वदति किन्तु विद्यालये वदति। तस्य कारणं किं भवेत् एव। अत्र पश्यामः चेत् समीचीनं विकल्पं भवति, तस्याः विचाराणां स्वीकृतिः अत्र मिलति, तस्य विचाराणां स्वीकृतिः अत्र लभ्यते विद्यालये। स यत्किमपि वदति तस्य विचारस्य स्वीकृतिः एव ददाति। अतः सम्यक् विकल्पः अत्र भवति द्वितीयविकल्पः एव। बहुवार्तालापं कर्तुं विद्यालये अवसरः मिलति, अतः सः न करोति इति न, स्वगृहं तस्य न रोचते, अतः एतदपि भवितुं कदाचित् अर्हति, किन्तु द्वितीयविकल्पः यतो हि अस्ति अतः प्रथमविकल्पः न भवितुम् अर्हति। शिक्षककक्षायाम् अनुशासनविषये लक्ष्यं न ददाति, अतः सः अधिकं वार्तालापं करोति, अतः एतदपि अशुद्धम् अस्ति। अतः पश्यामः चेत् शुद्धं भवति अत्र, विद्यालये तस्याः विचाराणां स्वीकृतिः लभ्यते एव। परवर्ती प्रश्नः अस्ति, छात्राणां सुलेखः, लेखनशैली, अभिव्यक्तिः च के प्रश्नाः न परीक्ष्यन्ते। छात्रस्य सुन्दरलेखः, लेखनशैली, पुनश्च अभिव्यक्ति इत्यादि सर्वं कुत्र वयं परीक्षणं कर्तुं न शक्नुमः। वस्तुनिष्ठप्रश्नद्वारा, निबन्धात्मकप्रश्नद्वारा, लघुत्तरात्मकप्रश्नद्वारा, अतिलघुत्तरात्मकप्रश्नद्वारा। अत्र पश्यामः चेत् समीचीनं विकल्पं भवति वस्तुनिष्ठप्रश्नद्वारा, यतोहि अत्र उत्तरं पूर्वं सुनिश्चितम् अस्ति एव। भारते कति भाषाः सन्ति इति प्रश्नमस्ति, तत्र 22 इति विकल्पः पूर्वमेव भवति एव। अतः अनेन छात्राणां वयं छात्रस्य हस्ताक्षरविषये ज्ञानं प्राप्तुं न शक्नुमः, तस्य भाषाशुद्धता कियत् अस्ति, तस्य व्याकरणज्ञानं कियत् अस्ति, तस्य अभिव्यक्तिः कथम् अस्ति, एतत् किमपि वयं वक्तुं न शक्नुमः एव। अतः कीदृशी परीक्षाद्वारा नाम छात्राणाम् एतद् परीक्षणं कर्तुं न शक्नुमः इत्युक्ते वस्तुनिष्ठपरीक्षा इति भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। भाषादक्षतायां के द्वे तत्त्वे सन्निवेष्टे। भाषादक्षतायाः नाम ज्ञानार्थं, मूल्याङ्कनार्थं के द्वे तत्त्वे सन्निवेष्टिते। किं द्वयं नाम तत्त्वमस्ति यद्द्वयं सन्निवेष्टितम् अस्ति एव। योग्यम् उच्चारणं, गम्भीरतया पठनं च, लिप्यन्तरणं, सुन्दरं हस्ताक्षरं च, शुद्धता, धाराप्रवाहः च, द्रुतपठनं, क्रमवीक्षणं च। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र किं भवितुम् अर्हति, भाषादक्षतायाः नाम अत्र तत्त्वद्वयं सन्निवेष्टितमस्ति।
भाषादक्षतानिमित्तम् अत्र कार्यद्वयम् अस्माकं भवेत्। तत्र शुद्धता धाराप्रवाहः च। छात्रः भाषाक्षेत्रे कियत् शुद्धं वदति तस्य धाराप्रवाहः कियत् अस्ति एतद्द्वयम् अस्माकं सर्वदा द्रष्टव्यमेव। अतः भाषादक्षतानिमित्तं सन्निवेष्टिद्वयम् एकम् अस्ति धाराप्रवाहः, अन्यम् एकम् अस्ति शुद्धता एव। परवर्ती प्रश्नः अस्ति कयि अमूर्तवस्तुनः सङ्कल्पना मूर्तिमयी भवति। पुनः एतत् समानप्रश्नः अस्ति एव। अत्र सम्यक् विकल्पः भवति चित्रद्वारा वयम् अमूर्तवस्तुं मूर्तिवत् एव दर्शयामः एव। इति चषकः इति विषयः अस्ति, इदानीं समीपे चषकः नास्ति, अतः वयं किं कुर्मः, एकं चित्रमेव चषकस्य एव दर्शयामः, तेनापि ज्ञानं भवति एतत् चषकः इति। परवर्ती प्रश्नं प्रति गच्छामः। अन्तिमप्रश्नः अस्ति भाषा अधिगमः सहजतया भविष्यति यदि पाठ्यपुस्तकानि न पाठ्यन्ते, परीक्षा न भवति, छात्रः प्राचुर्यं वातावरणं छात्र भाषाप्राचुर्यं वातावरणं प्राप्नुयुः, लेखनात् पूर्वं व्याकरणस्य अभ्यासार्थम् अधिकः समयः दीयते। छात्राणां भाषा अधिगमः सहजतया कदा भविष्यति इति प्रश्नं करोति एव। अत्र पश्यामः चेत् यदि भवन्तः पाठ्यपुस्तकानि यदि न पाठयिष्यन्ति कथं सः भाषाविषये ज्ञास्यति। अतः प्रथमं विकल्पम् अशुद्धमेव। परीक्षा न भवति चेत् सः अग्रे चिन्तयति हाँ परीक्षा न भवति किमर्थं वा पठामः, अतः मूल्याङ्कनम् आवश्यकम्, अतः परीक्षा न भवेत् एतद् आप्शन् अपि अशुद्धमेव। छात्रः भाषाप्राचुर्यं वातावरणं प्राप्नुयुः, छात्राणां भाषा अधिगमनिमित्तं भाषा शुद्धतानिमित्तं तादृशी भाषा परिवेशस्य आवश्यकं भवति यत्र सर्वे अपि समुच्चारितशब्दानां प्रयोगं कुर्यात्, तत्र वातावरणं सम्यक् भवेत्। अतः सम्यक् विकल्पः भाषा प्राचुर्यवातावरणं प्राप्नुयुः। परवर्ती विकल्पः अस्ति लेखनात् पूर्वं व्याकरणस्य अभ्यासार्थम् अधिकसमयः न दीयते। लेखनात् पूर्वं यदि व्याकरणस्य अभ्यासार्थम् अधिकं समयं ददाति चेत् छात्रस्य विकासः न भवति। अतः समुचितविकल्पः अत्र छात्राः भाषाप्राचुर्यं वातावरणं प्राप्नुयुः इति। इतः पूर्वम् अहम् एकं नाम तत्र सामान्यदोषः अभवत् एव। भारते कति सूच्यं कति अष्टमनुच्छेदे कति भाषाः सन्ति इत्युक्ते 22 भाषाः सन्ति इति अहम् उक्तवान्, किन्तु तेन सह एका इतोपि वैदेशिकभाषा भवति, सा भवति आङ्ग्लभाषा, इङ्ग्रजीभाषा। अतः वक्तुं शक्नुमः अष्टमनुच्छेदे कति भाषाः सन्ति इत्युक्ते 22, तैः साकम् अन्येका योजितभाषा का अस्ति इत्युक्ते सा भवति इङ्ग्राजीभाषा इति। एतदेव अद्यतनसत्रमासीत् मित्राणि, यत्र वयं शिक्षणमूल्याङ्कनं पुनश्च भाषाशुद्धता इतोपि भाषामनोविज्ञानसम्पर्के चर्चां कृतवन्तः। पुनश्च अग्रे मिलामः, तत्र इतोपि अन्येषु विषयेषु अपि चर्चां कुर्मः। तावत्पर्यन्तं विरमामि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरं। धन्यवादः। यदि कक्षासम्पर्कीय कापि समस्या भवति तर्हि प्रष्टुम् अर्हन्ति एव कमेण्ट् बाक्स् मध्ये। अस्तु मित्राणि, नमस्कारः, शुभरात्रिः।